மாதாமக வர்க்கம் புருஷர்கள். உதீரதாம் அவரே உத்பராசः உன்மத்தியமாः பிதரः சௌம்யாசः அசுய்யः ஈயுः அவருக்காः ऋतज्ञाः तेनो वन्तु पितरो हवेषु गोत्रान् शर्मणः वसुरूपान् अस्मत् मातामहान् स्वधा नमस्तर्पयामि अंघिरसोणः पितरः नवग्वाः अथर्वाणः भृगवः सौम्यासः तेषाहं भजं सुमतौ यज्ञियानाम् अपिभद्रे सौमनसे स्याम गोत्रान् शर्मणः वसुरूपान् अस्मत् मातामहान् स्वधा नमस्तर्पयामि आयं तुनः पितरः मनोजवसः अग्निष्वात्ताः पचिभिः देवयानैः अस्मिन् यज्ञे स्वधया मदन्तु अधिब्रुवन्तु ते अवन्त्वस्मान् गोत्रान् शर्मणः वसुरूपान् अस्मत् मातामहान् स्वधा नमस्तर्पयामि ऊर्जं वहन्तीः अमृतं घृतं पयः कीलालं परिसृतं स्वधास्ते तर्पयत मे मातुः पितॄन् गोत्रान् शर्मणः रुद्ररूपान् अस्मत् मातुः पितामहान् स्वधा नमस्तर्पयामि मातुः पितृभ्यः स्वधाविभ्यः स्वधा नमः मातुः पितामहेभ्यः स्वधाविभ्यः स्वधा नमः मातुः प्रपितामहेभ्यः स्वधाविभ्यः स्वधा नमः अक्षन्मातुः पितरः गोत्रान् शर्मणः रुद्ररूपान् अस्मत् मातुः पितामहान् स्वधा नमस्तर्पयामि ये चेह मातुः पितरः ये चनेह याग्श्च विद्मयान् उचन प्रविद्मा अग्नेतान् वेत्थ यदि ते जातवेदः तया